जय माँ अम्बे, जय माँ जगदम्बे। प्रिय सज्जनों, आज हम आपको R K अद्भुत ज्ञान दर्पण चैनल के माध्यम से माँ जगत जननी जगदम्बा श्री दुर्गा जी को प्रसन्न करके उनकी कृपा प्राप्त करके मनोवांछित कामनाओं को पूर्ण करने के लिए बहुत ही सरल और संक्षिप्त विधि का वर्णन कर रहे हैं, जिस विधि को कम से कम पढ़ा और बिना पढ़ा लिखा व्यक्ति भी माँ जगदम्बा को प्रसन्न करके अपनी सभी मनोकामनाओं को पूरी कर सकता है। प्रिय सज्जनों, माँ के समान दयालु दुनिया में और कोई ना हुआ है, ना है और ना कभी हो सकता है, क्योंकि माँ अपने बच्चों के सभी अपराधों को क्षमा कर देती है। पुत्र कुपुत्र भले ही हो जाए, परंतु माता कभी कुमाता नहीं होती है। बस यही दृढ़ विश्वास करके सच्चे और पवित्र मन से इस संक्षिप्त विधि के द्वारा माँ का पूजन और पाठ करके अपनी मनोकामना पूरी करें। जो मनुष्य सच्चे पवित्र मन से माँ की आराधना करता है, उसके घर में कभी किसी भी वस्तु की कमी नहीं होती है। धनहीनों को धन धान्य की प्राप्ति होती है, विद्याहीनों को विद्या, संतानहीनों को संतान की प्राप्ति होती है तथा कन्याओं को सुंदर सदाचारी और गुणवान पति की प्राप्ति होती है और सुहागिनों को सौभाग्य की प्राप्ति होती है तथा उसके घर में भूत प्रेत जैसी व्याधाएं कभी भी प्रवेश नहीं कर पाती हैं। माँ उसके परिवार की हर प्रकार से रक्षा करती हैं और मृत्यु होने के बाद उसे देवताओं के लोक की प्राप्ति होती है। इसलिए इस सरल विधि से आराधना करके माँ की कृपा अवश्य प्राप्त करना चाहिए। विधि इस प्रकार से है। प्रातःकाल ब्रह्म मुहूर्त में स्नान आदि से निवृत्त होकर शुद्ध पवित्र होकर शुद्ध पवित्र वस्त्र पहनकर घर के किसी शुद्ध एकांत स्थान की भूमि को गाय के गोबर से लीपकर, यदि घर का फर्श पक्का हो तो जल से पोंछा लगाकर उसे शुद्ध कर लें और चौकी पर लाल वस्त्र बिछाकर उस पर माँ जगदम्बा की मूर्ति स्थापित करके ऊन के आसन पर पूर्व की ओर मुख करके बैठ करके अपनी सामर्थ्य के अनुसार माँ जगदम्बा का चावल, चंदन, रोरी, पुष्पादि से श्रद्धापूर्वक पूजन करें। धूप दीप दिखाकर, घी का दीपक जलाकर श्रद्धा भक्ति से यह पाठ प्रारंभ करें। पाठ इस प्रकार से है। शिवोवाच देवी त्वं भक्तसुलभे सर्वकार्य विधायिनी कलौ हि कार्य सिद्ध्यर्थमुपायं ब्रूहि यत्नतः। देव्युवाच शृणु देव प्रवक्ष्यामि कलौ सर्वेष्ट साधनं मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते। ॐ अस्य श्री दुर्गा सप्तश्लोकी मंत्रस्य नारायण ऋषिः अनुष्टुप छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवताः। श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः। ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रक्षति। दुर्गे स्मृता हर्ष भीतमशेष जन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकारणाय सदा दृचित्ता। सर्वमंगलमंगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके गौरी नारायणी नमोस्तुते। शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्थे हरे देवी नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयविस्त्राहिनो देवी श्री दुर्गे देवी नमोस्तुते। रोगान शेषान पहंसी तुष्टा रुष्टा तु कामान सकलान भीष्टान त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता हर्माश्रितां प्रयान्ति। सर्वाबाधा प्रशमनं त्रैलोक्यसखिलेश्वरी एवमेव त्वया कार्यमसद्वैरविनाशनम्। या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। प्रथमं शैलपुत्री, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं, पञ्चमं स्कन्दमातेति, षष्ठं कात्यायनीति च, सप्तमं कालरात्रीति महागौरीति च अष्टकं, नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृते भद्रायै नियताः प्रणताः स्मताम्। ॐ रक्तबीजवधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दुषो जहि। या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पाठ पूरा होने के बाद माँ की आरती करें तथा प्रणाम करके, साष्टांग प्रणाम करके जाने अनजाने में हुए अपने सभी अपराधों के लिए माँ जगदम्बा से क्षमा प्रार्थना करें। प्रिय सज्जनों, प्रतिदिन ऐसा करने से कुछ ही दिनों में माँ जगदम्बा कृपा करके साधक की सभी मनोकामनाओं को पूर्ण कर देती हैं। इसमें तनिक भी संदेह नहीं है। यदि आप भी माँ के भक्त हैं और माँ की कृपा चाहते हैं तो इस वीडियो को लाइक और शेयर अवश्य करें ताकि अधिक से अधिक लोग माँ की कृपा प्राप्त कर सकें। कमेंट में जय माता दी अवश्य लिखें। जय माँ अम्बे, जय माँ जगदम्बे।